हरिः ओम तत्सत्। श्रीमते रामचंद्राय नमः। ओम परमहंसा स्वादित चरणकमल चिन्मकरंदाय भक्तजनमानस निवासाय श्रीरामचंद्राय नमः। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ति हृदये संवित् तं सिंहमहं भजे। विश्वसर्ग विसर्गादि नवलक्षण लक्षितं श्रीकृष्णाख्यं परं धामं जगद्धाम नमामि तत्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्री सीतानाथ समारंभं श्रीरामानन्दार्य मध्यमम् अस्मदाचार्य पर्यन्तं वन्दे श्रीगुरुपरम्पराम्। अथ सप्तमोऽध्यायः। शौनक उवाच निर्गते नारदे सूत भगवान् बादरायणः श्रुतिवंस्तदभिप्रेतं ततः किं करमोद्विभु। सुत उवाच ब्रह्मनद्यां सरस्वत्यामाश्रमः पश्चिमे तटे सम्यप्रास इति प्रोक्त ऋषीणां सत्रवर्धनः। तस्मिन् स्वाश्रमे व्यासो बदरी खण्डमण्डिते आसीनोपस्पृश्य प्रणीदधौ मनः स्वयं भक्तियोगेन मनसि सम्यक् प्रणिहिते मले अपश्यत् पुरुषं पूर्वं मायां च तदपाश्रयम्। यया सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परोऽपि मनुतेनर्थं तत्कृतं चाभिपद्यते। अनर्थोपशमं साक्षात् भक्तियोगमधक्षजे लोकस्या जानतो विद्वांश्चक्रे सत्त्वत संहितं यस्यां वै श्रूयमाणायां कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसा शोकमोहभयापहा। ससंहितं भागवतीं कृत्वानुक्रम्य चात्मजं सुखमध्यापयामाश निवृत्तिनिरतं मुनिः। शौनक उवाच स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीमेतामात्मा रामः समभ्यसत्। सुत उवाच आत्मा रामाश्च मुनयो निर्गन्था अप्युरुक्रमे कुर्वन्त्यहैतुकी भक्तिमित्थं भूतगुणो हरिः। हरेर्गुणाक्षिप्तमतिर्भगवान् बादरायणिः अध्यगान्महदाख्यातं नित्यं विष्णुजनप्रियः। परीक्षितोऽथ राजर्षे जन्म कर्म विलापनं संस्थं च पाण्डुपुत्राणां वक्ष्ये कृष्णकथोदयम्। यदा मृधे कौरवसृञ्जयानं वीरेष्वथो वीरगतिं गतेषु भृकोदराविद्धगदाभिमर्श भग्नो रुदण्डे धृतराष्ट्रपुत्रे भर्तुः प्रियं द्रौणीरिति स्म पश्यन् कृष्णासुतानं स्वपतं शिरंसि उपाहरत् विप्रियमेव तस्य तत् जुगुप्सितं कर्म विगर्हयन्ति माता शिशूनां निधनं सुतानं निशम्य घोरं परितप्यमाना तदारोदद्वास्ककलाकुलाक्षी तं सान्त्वयन्नाह किरीटमाली। तदा शुचस्ते प्रमृजामि भद्रे यद् ब्रह्मबन्धो शिराततायिनः गाण्डीवमुक्तै विशिखैरुपाहरे त्वक्रम्य जत्स्नास्यसि दग्धपुत्रा इति प्रियं वल्गु विचित्रजल्पैः ससान्त्वयित्वाच्युतमित्रसूतः अन्वद्रबद्धंशित उग्रधन्वा कपिध्वज गुरुपुत्रं रथेन तमापतन्तं सविलक्ष्य दूरन् कुमारोद्विग्नमनारथेन पराद्रवत्प्राणपरीप्सुरुर्व्यं यावद्गमं रुद्रभयार्यथार्कः। यदा शरणमात्मानमैक्षत श्रान्तवाजिनम् अस्त्रं ब्रह्मशिरोमेन आत्मत्राणं द्विजात्मजः अथोपस्पृश्य सलिलं सन्दधे तत्समाहितः अजानन्नुपसंहारं प्राणकृच्र उपस्थिते। ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः। अर्जुन उवाच कृष्ण कृष्ण महाभाग भक्तानाम भयङ्कर त्वमेकदैहमानानामपवर्गोऽसि संश्रुतेः। त्वमाद्यः पुरुषः साक्षादीश्वरः प्रकृते परः
मायं व्युदस्य चिच्छक्त्या कैवल्ये स्थितात्मनि स एव जीवलोकस्य माया मोहितचेतसः विधत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणं तथायं चावतारस्ते भुवो भारजिहीर्षया स्वानं चानन्यभावानामनुध्यानाय चा सकृत् किमिदं स्वित्कुतो वेति देवदेव न वेद्म्यहं सर्वतोमुखमायाति तेज परमदारुणं श्रीभगवानुवाच वेत्थेदं द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितं नैवासौ वेदसंहारं प्राणबाध उपस्थिते न ह्यस्यान्यतमं किञ्चिदस्त्रं प्रत्यवकर्षणं जयस्त्रतेज उन्नद्धमस्त्रज्ञो ह्यस्त्रतेजसा सुतोवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनः परवीरः स्पृष्ट्वापस्तं परिक्रम्य ब्राह्मं ब्रह्माय सन्दधे संहत्यान्योन्यमुभयोस्तेजसि सरसंवृते आवृत्य रोदसीखं च बभृद्धातेर्कवह्निवत् दृष्ट्वास्त्रतेजस्तु तयोस्त्रीन्लोकान् प्रहदन्महत् दह्यमानः प्रजाः सर्वाः सांवर्तकममं सत प्रजोपप्लवमालक्ष्य लोकव्यतिकरं च तत् मतं च वासुदेवस्य सञ्जाहारार्जुनोद्वयं तत आसद्य तरसा दारुणं गौतमीसुतं बबन्धामरसतं रक्ष्य पशुं रसनया यथा शिबिराय निरीक्षन्तं दाम्ना बद्ध्वा रिपुम्बलात् प्राहार्जुनं प्रकुपितो भगवानम्बुजेक्षणः मैनं पार्थार्हसि त्रातुं ब्रह्मबन्धुमिमं जहि योषावनागस सुप्ता नवधिन्निशि बालकान् मत्तं प्रमृत्तमुन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरथं भीतं नरीपुं हन्ति धर्मवित् स्वप्राणाञ्जः परप्राणैः पपुष्णात्य घृणः खलः तदवधस्तस्य हि श्रेयो यद्दोषाद्यत्यधः पुमान् प्रतिश्रुतं च भवता पाञ्चाल्यै शृण्वतो मम आहरिष्ये शिरस्तस्य जस्ते मानिनि पुत्रः तदसौ बध्यतं पाप आतत्यायात्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलपांशनः एवं परीक्षता धर्मं पार्थः कृष्णेन चोदितः नैच्छद्धन्तुं गुरुसुतं यद्यप्यात्महनं महान् अथोपेत्य स्वशिबिरं गोविन्द प्रियसारथिः न्यवेदयत्तं प्रियायै शोचन्त्या आत्मजान्हतान् तथा हृतं पशुवत्पाशबद्ध मवाङ्मुखं कर्म जुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोसुतं वामस्वभावा कृपया न नाम च उवाच चास हन्त्यस्य बन्धनानयनं सति मुच्यतामेष ब्राह्मणो नितरां गुरुः सरहस्यो धनुर्वेदः सविसर्गोपशंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगाद् वीरसुः कृपी तद्धर्मज्ञ महाभाग भवद्भिर्गौरवं कुलं ब्रुजीनं नार्हति प्राप्तुं पूज्य वन्द्यमभीक्ष्णस मारोदीदस्य जननी गौतमी पतिदेवता यथाहमृतवत्सार्ता रोदिम्य श्रुमुखी मुहुः यैः कोपितं ब्रह्मकुलं राजन्यैरजितात्मभिः तत्कूलं प्रदहत्याशु सानुबन्धं सुचार्पितं सुतोवाच धर्म्यं न्यायं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञः प्रत्यनन्दद्वचो द्विजः नकुलः सहदेवश्च जुजुधानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्ये यश्च योषितः तत्राहामर्षितो भीमस्तस्य श्रेयान्वधः स्मृतः न भर्तूनात्मनश्चार्थे जोहन् सुप्तान् शिशून् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युरिदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्य आततायैर्वधार्हणः मयैवोभयमात्मा तं परिपाह्यनुशासनं कुरु प्रतिश्रुतं सत्यं यत्तत् सन्त्वयता प्रियं
प्रियं च भीमसेनस्य पाञ्चल्या मह्यमेव च। सुतोवाच अर्जुनः सहसाज्ञाय हरेर्हार्दमथासिना मणिं जहार मूर्धन्यं द्विजस्य सह मूर्धजं विमुच्य रसनाबद्धं बालहत्याहतप्रभं तेजसा मणिना हीनं शिबिरान्नीरजापयत् वपनं द्रविणादानं स्थानानिर्ज्यापनं तथा एष हि ब्रह्मबन्धूनां वधो नन्यस्ति दैहिकः। पुत्रशोकातुराः सर्वे पाण्डवाः सह कृष्णया स्वानमृतानं यत्कृत्यं चक्रुर्निर्हरणादिकम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्रौणी निग्रहो नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ अष्टमोऽध्यायः। सुत उवाच अथ ते सम्परेतानं स्वानामुदकमिच्छतं दातुं सकृष्णा गंगायां पुरस्कृत्य जजुस्त्रियः ते निनियोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादब्ज रजपूत सरिज्जले तत्रासीनं कुरुपतिं धृतराष्ट्रं सहानुजं गान्धारीं पुत्रशोकार्तं पृथां कृष्णं च माधवः सान्त्वयामास मुनिभिर्हतबन्धुन् सुचार्पितान् भूतेषु कालस्य गतिं दर्शयन्न प्रतिक्रियाम् साधयित्वा जातशत्रोः स्वराज्यं कितवैर्हृतं घातयित्वा सतोराज्ञ कचस्पर्श क्षतायुषः याचयित्वा स्वमेधैस्तं त्रिभिरुत्तमकल्पकैः तद्जसः पावनं दिक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च सैन्योद्धव संयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुं कृते मतिर्ब्रह्मन् द्वारकारथमास्थितः उपलेभेभिधावन्तीमुत्तरं भयव्यूहलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वद्भयं पश्ये यत्र मृत्युः परस्परम् अभिद्रवति मामीश सरस्ताप्ता यशो विभो कामं दहतु मां नाथ मामे गर्भो निपात्यताम्। सुतोवाच उपधर्ज्य वचस्तस्या भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रोणेरस्त्रमबुध्यतः तर्ह्येवाथ मुनिश्रेष्ठ पाण्डवाः पञ्चसायकान् आत्मनोऽभिमुखान् दीप्ता नालक्ष्यास्त्राण्युपाददुः व्यसनं वीक्ष्य तत्तेषा मनन्य विषयात्मनं सुदर्शनेन स्वास्त्रेण स्वानं रक्ष्यं व्यदात् विभुः अन्तस्थ सर्वभूतात्मा जोगेश्वरो हरि अन्तस्थ सर्वभूतानामात्मा जोगेश्वरो हरि सोमायया वृणोद्गर्भं वैराट्यः कुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्तुमोघं च प्रतिक्रियं वैष्णवं तेज आसाद्य समसंयद्भृगुद्वः मामंस्था ह्यत्यदाश्चर्यं सर्वाश्चर्यमयेच्युते ज इदं मायया दिव्या सृजत्यवतिहन्त्यजः ब्रह्मतेजो विनिर्मुक्तैरात्मजैः सह कृष्णया प्रयाणाभिमुखं कृष्णमिदमाह पृथा सती कुन्त्युवाच नमस्ये पुरुषत्वाद्यमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितं मायाजवनिकाच्छन्नमज्ञाधो ह्यजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानां मुनीनाममलात्मनां भक्तियोग विधानार्थं कथं पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविन्दाय नमो नमः नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजंघ्रये यथा हृषिकेश खलेन देवकी कंसेन रुद्धाति चिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विसन्महाग्नेः पुरुषाददर्शना दशत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतो
द्रौण्यस्त्रतस्तास्म हरेभिरक्षिताः विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यस्याद पुनर्भवदर्शनं जन्मैश्वर्य श्रुत श्रीभिरेधमान मदः पुमान् नैवार्हत्यभिधातुं वै त्वाम किञ्चन गोचरम् नमो किञ्चन वित्ताय निवृत्त गुणवृत्तये आत्मा रामाय सन्ताय कैवल्यपतये नमः मन्ये त्वं कालमीशान मनादिनिधनं विभुं समं चरन्तं सर्वत्र भूतानं जन्मिथ कलि न वेद कश्चित् भगवंश्चिकीर्षितं तवेहमान्यस्य नृणां विडम्बनं न जस्य कश्चिदयितोऽस्ति कहिर्चित् द्वैष्यश्च जस्मिन् वसमामतिर्नृणां जन्म कर्म च विश्वात्मा न जस्या कर्तुरात्मनः तिर्यं ऋषिषु जादशु तदत्यन्त विडम्बनं गोप्या ददे त्वयि कृता गसिदाम तावत् या ते दशाश्रुकलिलाञ्चन सम्भ्रमाक्ष्यं वक्त्रं निनीय भयभावनया स्थितस्य सा मां विमोहयतिभिरपि जद्विभेति केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये जदोः प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्यं जाचितोऽभ्यगात् अजस्तोमस्य क्षेमाय वधाय च सुरद्विषं भारावतरणा यान्ये भुवो नाव इवो दधौ सिदन्त्या भूरिभारेण जाता ह्यात्मा भुवार्थितः भवेस्मिन् कृष्यमानानामविद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीष्मसा स्मरन्ति नन्दन्ति तवेहितं जनाः त्वयैव पश्यन्त्यचिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् अप्यद्यनस्त्वं सुकृते हितप्रभो जहाससि स्वीत्सुहृदोऽनुजीविनः येषां न चान्यद् भवतः पदाम्बुजात् परायणं राजसुजोजितं हसम् के वयं नाम रूपाभ्यां जदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि हुसिकाणीमवेशितुः नेयं शोभिष्यते तत्र यथेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षण विलक्षिते इमे जनपदा स्वोर्ध्वा सुपक्वौषधिविरुधः वनाद्रिन्न द्युदन्वन्तो ह्यदन्ते तव वीक्षितैः अथ विश्वेषु विश्वात्मन् विश्वमूर्ते स्वके सुमे स्नेहपाशमिमं छिन्दि दृढं पाण्डुषु वृष्णिषु त्वयि मे नन्यविषया मतिमधुरपते सकृत् रतिमुद्वहता बद्धा गंगे वौघमुदन्वति श्रीकृष्ण कृष्ण सख वृष्ण्य स्वभावनिध्रु राजन्यवंशदहनानपवर्गवीर्य गोविंद गोदीज सुरार्ति हरारवतार योगेश्वराखिल गुरो भगवन् नमस्ते सुतौवाच पृथयेत्तं कल्पदे परिणुताखिलोदयः मंदं जहास वैकुंठो मोहयन्नीव मायया ताम्बाणमित्युपामन्त्र्य प्रविश्य गजसाह्वयं स्त्रियश्च स्वपुरं जास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरीश्वरोरेहाज्ञै कृष्णेनाद्भुतकर्मणा प्रबोधितो इतिहासैर्नाबुध्यत शुचार्पित आहोराजा धर्मसुतश्चिन्तयन् सुहृदां वधं प्राकृतेनात्मना विप्राः स्नेहमोहवशं गत अहो मे पश्यताज्ञानं हृदि रूढं दुरात्मनः पारक्यस्यैव देहस्य बहव्य मे क्षौहिणीर्हता बालद्विज सुहृन् मित्र पितृ भ्रातृ गुरुद्रः न मे स्यान्निन्द्रयान्मोक्ष्यो ह्यपि वर्षायुतायुतैः नैनो राज्ञः प्रजाभर्तुर्धर्मयुद्धे वधद्विषम् इति मे न तु बोधाय कल्पते शासनं वच स्त्रीणां बद्धत बन्धूनां द्रोहो सा योसा विहोत्थितः कर्मभिगृहमेधीर्यै नाहं कल्पव्यपोहितुं यथा पङ्केन पङ्काम्भ सुरया वा सुराकृतं
भूतहत्यां तथैवैकं न यज्ञैर्माष्टुमर्हति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कुन्ती युधिष्ठिर स्तुतिर्नाम नामोऽष्टमोऽध्याय। श्रीकृष्णार्पणमस्तु। अथ नवमोऽध्यायः। सुत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्रागाद् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे यदस्वै स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्रा व्यासौधौम्यादयस्तथा भगवानपि विप्रर्षे रथेन स धनञ्जयः स तैर्व्यरोच्यत नृप कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिव्यश्च्युतमिवामरम् प्रणेमुः पाण्डवा भीष्मं सानुगाः सह चक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवं पर्वतो नारदो धौम्य भगवान् बादरायणः बृहदस्व भरद्वाज सशिष्य रेणुकासुतः वसिष्ठ इन्द्र प्रमदस्त्रितो गृत्समदोषितः कक्षिवन् गौतमोत्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलः शिष्यैरुपेत आजग्मो कश्यपाङ्गीरसादयः तान् समेतान् महाभागानुपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात्तविग्रहं पाण्डुपुत्रानुपासीनान् प्रश्रय मे प्रेम संगतान् अभ्याचष्टानुरागाश्रयै रन्धीभूतेन चक्षुषा अहो कष्टो मोहो न्याज्यं यज्जूयं धर्मनन्दनाः जीवितुं नार्हत क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थिते तीरथे पाण्डौ वृथा बालप्रजावधूः जुष्मत्कृते बहुन् क्लेशान् प्राप्ता तोकवती मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियं सपालो यद्वसे लोको वायोरिव घनाबलिः यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णोस्त्रीगण्डिवं चापं सुहृत्कृष्णस्ततो विपत् न ह्यस्य कर्हिचिद्राजन् पुमान् वेद विधित्सितं यद्विजिज्ञासया मुक्ता मुह्यन्ति कवयोऽपि तस्मादिदं दैवतन्त्र्यं व्यवस्य भरतर्षभ तस्यानुविहितो नाथ पाहि प्रजाप्रभो एष वै भगवान् साक्षादाद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरसि वृष्णिषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षि नारदः साक्षात् भगवान् कपिलो नृप जम्मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरो सचिवं दूतं सौहृदादथ सारथिं सर्वात्मनः समुद्रुशो ह्यद्वयस्यानहं कृतेः तत्कृतं मतिवैषम्यं निरवध्यस्य न क्वचित् तथाप्यैकान्तभक्तेषु पश्य भूपानुकम्पितं जन्मेस्तुंस्त्यजत साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश्य मनोजस्मिन् वाचा जन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोल्लसन् मुखं भुजोद्यानपथश्चतुर्भुजः। सुत उवाच युधिष्ठिरस्तदा कर्ण्य शयानं सरपञ्जरे अपृच्छन् विविधान् धर्मानुशीनं च नुशृण्वतां पुरुषस्वभावविहितं यथा वर्णं यथाश्रमं वैराग्यरागोपाधिभ्या माम्नातो भयलक्षणन् दानधर्मन् राजधर्मन् मोक्षधर्मन् विभागसः स्त्रीधर्मन् भगवद्धर्मन् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायन् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः सजोगिनः छन्दमृत्योर्वाञ्छितस्तुत्तरायणः तदोपसंहृत्य गिरः सहस्रणी विमुक्तसङ्गं मन आदिपुरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते मेलितद्रुव्यधारयत्
विशुद्धया धारणया हता शुभ स्तदीक्षये वा सुगतायुधव्यथ निवृत्त सर्वेन्द्रिय वृत्ति विभ्रम स्तुष्टावजन्यं विसृजनार्दनम् भीष्म श्री भीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवती सात्वत पुंगवे विभुम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपेयुषि यद्भव प्रवाह त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने बपुरलककुला वृताननाब्जं विजयसखेरतिरास्तु मे नवद्या जुधितुरगरजो विजृम्भिस्व कचलुलिताश्रमवार्ज्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमान त्वचि विलसत्कवचेस्तु कृष्ण आत्मा सपदि सखि वचे निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवती परसैनिका युरक्ष्णा कृतवती पार्थ सखेरतिर्ममास्तु व्यवहितपृतना मुखं निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया जस्मरण शरणरति परमस्य तस्य मेस्तु स्वनिगमपहाय मत्प्रतिज्ञं ऋतमधिकर्तुमवाप्लुतो रथस्थः धृतरथचरणो व्ययाचलद्गु हरिरिव हन्तुमिभं गतो तरीयः शिखविशिखहतो विशीर्णदंसः क्षतज परिप्लुत आतता इनो मे प्रसवमभिससारमद्वधार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आतोत्रे धृतहयरस्मिनिति नीताश्रिये क्षणीये भगवतीरतिरस्तु मे मुमूर्षो जमिह निरीक्ष्य हता गताः स्वरूपम् ललितगतिविलासबल्गुहास प्रणय निरीक्षण कल्पितो रुमानः कृतमनुकृतवत्य उन्मदान्धः प्रकृतिगमगन् किल यास्य गोपबध्वः मुनिगणनृपवर्यसङ्कुलिन्तः सदसि युधिष्ठिरराजसूय एषाम् अर्हणमुपपेदईक्षणीयो मम दृशि गोचर एष विरात्मा तमिममहमजं शरीरभाजं हृदि हृदि धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोह। सुत उवाच कृष्ण एव भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यैमात्मनोमावेश्य स्वन्तः श्वास उपारमत् सम्पद्यमानमज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीव
दिनत्यये तत्र दुन्दुभयो नेदुर्देवमानवबाधितः शशंसु साधवो राज्ञं खत्पेतु पुष्पवृष्टयः तस्य निर्हरणादीनि संपरे तस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितो भवत् तुष्टुर्मुनयो हृष्टा कृष्णं तद्गुह्यनामभि ततस्ते कृष्णहृदयः स्वाश्रमन् प्रजजु पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ दशमोऽध्यायः। शौनक उवाच हत्वा स्वरिक्तस्पृध आततायिनो युधिष्ठिरो धर्मभृतं वरिष्ठः सहानुजै प्रत्यवरुद्ध भोजनः कथं प्रवृत्त किमकारसित्तत। सुत उवाच वंशं कुरोर्वंशदवाग्निनिर्हुतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वर युधिष्ठिरं प्रीतमना बभूवः निशम्य भीष्मोक्तमथाच्युतोक्तं प्रवृत्त विज्ञान विधूत विभ्रमः शशासगामिन्द्र इवाजिताश्रयः परिध्युपान्ता मनुजानुवर्तितः कामं बवर्ष पर्जन्यः सर्वकामदुघामहि शिशिचुस्म व्रजन्गाव पयसोधस्वतिर्मुदा नद्य समुद्रा गिरय सवनस्पतिविरुधः फलन्त्यसधय सर्वा काममन्रोतु तस्य वै नाधयो व्याधयो क्लेशा दैवभूतात्महेतवः अजातशत्रा बभवन् जन्तूनां राज्ञी करिः चेत् उषित्वा हास्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय स्वशुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिस्वज्याभिवाद्यतम् आरुरोह रथं कैश्चित् परिस्वक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च जुजुस्तुर्गौतमो जमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्यसुतादयः न सेहिरे विमुह्यन्तो विरहं सर्गधन्वनः सत्सङ्गान्मुक्तदुस्सङ्गो हातुं नोत्सोहते बुधः कीर्त्यमानं यशो यस्य सकृदाकर्ण्यरोचनं तस्मिन्यस्तधिय पार्था सहेरन् विरहं कथं दर्शन स्पर्श संलाप शयनासन भोजनैः सर्वे ते निमिषै रक्षै स्तमनुद्रुतचेतसः वीक्षन्त स्नेह संबन्धा विचेलुस्तत्र तत्र निरुन्धनुद्गलद्बाष्प मौत्कण्ठ्या देवकी सुते निर्जात्य गारान्नोद्भद्र मिति स्याद्बान्धवस्त्रिय मृदंग शंख भैर्यश्च वीणा पणवगोमुखः धुन्दुर्जानक घंटाद्या नेदुर्दुन्दुभयस्तथा प्रसाद शिखरारूढ़ा कुरुनार्ज्यो दिदृक्षया बभ्रुषो कुसुमै कृष्णं प्रेम व्रीडा स्मितेक्षणः सीतातपत्रं जग्राह मुक्ता दाम विभूषितं रत्नदण्डं गुडाकेशः प्रिय प्रियतमस्यः उद्धव सात्यकीश्चैव व्यजने परमाद्भुते विकर्ज्यमाणः कुसुमै रेजे मधुपतिः पथि अश्रूयन्ताशिष सत्या तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासीत् संजल्प उत्तम श्लोक चेतसं कौरवेन्द्र पुरस्त्रीणं सर्वश्रुति मनोहरः स वै किलायं पुरुषः पुरातनो य एक आसीदविशेष आत्मनि अग्रे गुणभ्य जगदात्मनीश्वरे निमीलितात्मन्निशिसुप्त शक्तिषु स एव भूय निजवीर्यचोदितं स्वजीवमायं प्रकृतिं शिश्रुक्ष्यतिम् अनामरूपात्मनि रूपनामनि विधित् समानोऽनुससार शास्त्रकृत् सवा अयं यत्पदमत्र सूरयो
जितेन्द्रियाय निर्जितमातरिस्वनः पश्यन्ति भक्त्योत्कलितान्मलात्मना नन्वेष सत्त्वं परिमार्ष्टुमर्हति सवा अयं सख्यानुगीतसत्कथे कथो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया सृजत्यपत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमोधियो नृपा जीवन्ति तत्रैष हि सत्त्वतः किल धत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि दधज्जुगे जुगे अहो अलम श्लाघ्यतमं यदोकुल मोहो अलम पुण्यतमं मधोर्वनं यदेश पुंसामृषभश्रियपति स्वजन्मना चक्रमणेन चञ्चति अहो बत स्वर्जसस्करी सस्तिरस्करी कुशस्थली पुण्यजसस्करी भुवः पश्यन्ति नित्यं यदनुग्रहे सितं स्मितावलोकं स्वपतिं स्मजत् प्रजाः नूनं व्रतस्नानहुतादिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति जासख्यधरामृतं मुहुः व्रजस्त्रियः समो मुहुर्जदाश्रयाः जाविर्ज शुल्केन हृता स्वयंवरे प्रमथ्य चैद्य प्रमुखान् हि सुष्मिणः प्रद्युम्न संबंबसुतादयो परा यश्चाहुता भौमवधे सहस्रशः एताः परं स्त्रीत्वमपास्तपेशलं निरस्तशौचं बत साधु कुर्वते यासं गृहात् पुष्करलोचनः पति न जात्वपैत्याहृतिभिर्हृदि स्पृशन् एवं विधा गदन्तीनां सगिरा पुरशो पुरजोषितं निरीक्षणेनाभिनन्दत् सस्मितेन यजो हरिः अजातशत्रुः पृतनं गोपीथाय मधुद्विष परेभ्यः शङ्कितः स्नेहात् प्राजुङ्क्त चतुरङ्गिणाम् अथ दुरागतन् सौरिः कौरवान् विरहातुरान् सन्निवर्त्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियैः कुरुजाङ्गलपञ्चालन् सुरसेनान् सजामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुधन्वमतिक्रम्य सौवीराभिरयो परन् आनर्तान् भार्गवोपागा च्रान्तबाहो मनाग्विभु तत्र तत्रत्रै हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चाद्गभीष्ठो गां गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषयोपख्याने श्रीकृष्णद्वारकागमनं नाम दशमोऽध्यायः। अथ एकादशोऽध्यायः। सुत उवाच आनर्तान् सौपव्रज्य स्वोर्ध्वान् जनपदान् स्वकान् दद्मोदरवरं तेषां विषादं समयन्निव सौच्चकाशे धवलोदरोदरो प्युरुक्रमस्याधरशोणिमा दध्मायमान करकंज संपुटे यथाब्जखंडे कलहंस उत्स्वनः तमुपसृत्य निनतं जगद्भय भयावहं प्रत्युज्जजु प्रजा सर्वा भर्तृदर्शनलालसाः तत्रोपनीतबलयो रविर्दीपमिवाद्रुताः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखा प्रोचुर्हर्ष गद्गदया गिरा पितरं सर्वसुहृदमवीतारमिवार्भकाः नतास्मते नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छतं परं न यत्र काल प्रभवेत् परं प्रभु परः प्रभु भवाय नस्त्वं भव विश्वभावन त्वमेव माता सुहृत् पति पिता त्वं सद्गुरुर्न परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम ओहो सनथा भवता स्म यद्वयं त्रैर्विष्टपानामपि दूरदर्शनं प्रेमस्मित स्निग्ध निरीक्षणाननं पश्येम रूपं तव सर्वसौभगं यर्ह्यम्बुजाक्षा पशशार भो भवन् कुरुन्मधुन्वाथ सुहृद्दिदृक्षया तत्राब्दकोटि प्रतिमक्षणो भवेत् रविं विनक्ष्णोरिव नस्तवाच्युत इति चोदिरिता वाचः प्रजानं भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीं मधुभोज दशारहारः कुकुरान्धकवृष्णिभिः
आत्मतुल्य बलैर्गुप्तं नागैर्भोगवतीमिव सवितुर्सर्पविभव पुण्यवृक्षलताश्रमे उद्यानोपवनारामैर्ब्रूत पद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणं चित्रध्वजपताकाग्रैरन्तः प्रतिहता तपं सम्मार्जित महामार्गरथ्यापणकचत्वरं सिक्तं गन्धजलैरुक्तं फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि गृहाणं च दध्यक्षतफलेक्षुभिः अलङ्कृतं पूर्णकुम्भैर्बलिभिर्धूपदीपकैः निशम्य पृष्ठमायन्तं वसुदेवो महामनः अक्रूरोश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च शम्भोजम्बवती सुतः प्रहर्षवेगोच्छसीत शयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः शशु मंगलैः शङ्खतुर्जनिनादेन ब्रह्मघोषेण चाद्रुताः प्रत्युजग्मो रथैर्हृष्टा प्रणयागतसाध्वसाः वारमुख्याश्च शतसो जानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भात कपलो वदनश्रियः नटनर्तकगन्धर्वा सुतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवंस्तत्र बन्धूनां पौराणामनुवर्तितां यथा विद्युपसंगम्य सर्वे सम्मानमादधे प्रभुवाभिवादनाश्लेष परस्परस्मिते क्षणैः आश्वस्य च स्वपाकेभ्य वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैः स्थविरैरपि आसीभिर्ज्योज्यमानोऽन्यै बन्दिभिश्चाभिसत्पुरं राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रिय हर्म्यन्यरुरुहुर्विप्र तदक्षणमहोत्सवाः नित्यं निरीक्ष्यमाणानां यदपि द्वारकौकशं नैव तृप्यन्ति हि दृशः श्रियोद्धामाङ्गमच्युतं श्रियो निवासो यस्योरः पानपत्रं मुखं दृशं बाहवलोकपालानं सारंगाणं पदम्बुजं सीतातपत्राव्यजनैरुपस्कृत प्रसूनवर्षैरभिवर्षितः पथि पिसङ्गवासावनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रो परिस्वक्ता स्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेह स्नूतपयोधरः हर्षविह्वलितात्मान शिशिचूर्नेत्रजैर्जलैः तथा विशत्स्वभावनं सर्वकाममनुत्तमं प्रसादयत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रश्य गृहानुपागतं विलक्ष्य सञ्जातमनो महोत्सवाः तत्तसुरारात् सहसा सनाशयात् साकं ब्रवीर्व्रीडितलोचनाननाः त्वमात्मजे दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतिं निरुद्धमप्याश्रवदम्बुनेत्रयो विर्लज्जतीनं भृगुवर्ज्य वैक्लवात् यद्यप्यसौ पार्श्वगतो रहोगतस्तथापि तस्याङ्घ्रिजुगं नवं नवं पदे पदे काविरमेत तत्पदा चल्लापि जच्छिर्न जहाति कहिर्चित् एवं नृपाणां क्षितिभारजन्मना मक्षौहिणीभिः परिवृत्त तेजसं विधाय वैरं श्वसनो यथानलं मिथो बधे नो परतो निरायुधः स एष नरलोकेऽस्मिन्नवतीर्ण सुमायया रेमे स्त्रीरत्नकूटस्थो भगवन् प्राकृतो यथा उद्दाम भाव पिशुना मलबल्गुहास व्रीडावलोकनिहतो मदनोऽपि जासं समूह्य चापमजहा प्रमोदोत्तमस्ता जस्तेन्द्रियं विमथितुं कुहकैर्न सेकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपौम्येन मनुजं व्याप्रोण्वानं यतो बुधः एतदीश नमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया तं मे निरेबला मूढाः स्त्रैणं चानुव्रतं रः अप्रमाणविदो भर्तुरीश्वरं मतयो यथा
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषयोपाख्याने कृष्णद्वारका प्रवेशो नामैकादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ द्वादशोऽध्यायः। शौनक उवाच अश्वत्थं नोपसृष्टेन ब्रह्मशीर्ष्णोरुतेजसा उत्तराया हतो गर्भ ईशेनाजीवितः पुनः तस्य जन्म महाबुद्धे कर्माणि च महात्मनः निधनं च यथैवासीत् सप्रेत्य गतवान् यथा तदिदं श्रोतुमिच्छाम गदितुं यदि मन्यसे ब्रूहि न श्रद्धधानानं यस्य ज्ञानमदाच्छुका। सुत उवाच अपीपलद्धर्मराज पितृवद्रञ्जयन् प्रजा निःस्पृह सर्वकामेभ्यः कृष्णपादब्जसेवया सम्पद क्रतवो लोका महिषी भ्रातरो मही जम्बुद्वीपाधिपत्यं च जशश्च त्रिदिवं गतः किं ते कामासुरस्पारः मुकुन्दमनसद्विजा अधिजमृहृदं राज्ञ क्षुधि तस्य यथेतरे मातुर्गर्भगतो वीर सतदा भृगुनन्दन ददर्श पुरुषं कञ्चित् दह्यमानोऽस्त्रतेजसा अङ्गुष्ठमात्रममलं स्फुरत्पुरट मौलिनम् अपिच्य दर्शनं श्यामं तडिद्वास समुच्युतं श्रमदीर्घचतुर्बाहुं तप्तकाञ्चनकुण्डलं क्षतजक्षं तदा पाणिमात्मनः सर्वतो दिशं परिभ्रमन्तमुल्काभं भ्रामयन्तं गदं मुहुः अस्त्रतेज स्वगदया निहारमिव गोपतिः विधमन्तं सन्निकर्षे पक्ष्यै पर्यैक्षत क इत्यसौ विधूय तदमेयात्मा भगवान् धर्मगुब्विभु मिशतो दशमास्यस्य तत्रैवान्तर्दधे हरिः ततः सर्वगुणोदरके सानुकूलग्रहोदये यज्ञे वंशधर पाण्ड भूय पाण्डुरिवौजसा तस्य प्रीतमना राजा विप्रैर्धौम्यकृपादिभिः जातकं कारयामास वाचयित्वा च मङ्गलं हिरण्यं गां महिं ग्रामन् हस्त्य स्वान्रूपतिर्वरन् प्रादात् स्वेन्न च विप्रेभ्यः प्रजातीर्थे सतीर्थवित् तमोचुर्ब्रह्मणास्तुष्टा राजानं प्रश्रयान्वितम् एष ह्यस्मिन् प्रजातन्तौ पुरूणं पौरवर्षव दैवेन प्रतिघातेन शुक्ले संस्थामुपेयुषि रातो वोनुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुरात इति लोके बृहत्श्रवः भविष्यति न सन्देह महाभागवतो महान्। युधिष्ठिर उवाच अप्यैष वंश्यान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तिता स्विद्यशसा साधुवादेन सत्तमा ब्राह्मणा ऊचुः पार्थ प्रजापिता सख्यादिक्ष्वाकुरिव मानवः ब्रह्मण्य सत्यसन्धश्च रामो दाशरथिर्यथा एतदाता शरण्यश्च यथा ह्यौषि नरशिवि यशो बीतनिता स्वानं दौष्यन्तिरिव जज्वनं धन्वीना मग्रणीणेश तुल्यश्चार्जुनयोर्द्वयो हुताश इव दुद्धर्ष समुद्र इव दुस्तर मृगेन्द्र इव विक्रांत निषेव्यो हिमवानिव तितिक्षुर्वसुधेवासो सहिष्णु पितराविव पीतामह सम साम्ये प्रसादे गिरिशोपमः आश्रय सर्वभूतानां यथा देवरमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुव्रतः रन्तिदेव इवोदारो यजातिरिव धार्मिकः धृत्या बलिसमः कृष्णे प्रह्लाद इव सद्ग्रह आहतैर्षोऽश्वमेधानं वृद्धानं पर्युपासकः राजर्षिणं जनयिता शास्तं चोत्पथगामिनं निग्रहिता कलेरेश भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युं द्विजपुत्रोपसर्जितात् प्रपश्यत उपसृत्य मुक्तसङ्गः पदं हरेः जिज्ञासितात्मजथात्म्यो मुनिर्व्याससुतादसौ हित्वेदं नृपगङ्गायां जास्यत्यद्धा कुतो भयम् इति राज्ञ उपादिश्य विप्राजातकोपोविदः लब्धा पतिचय सर्वे प्रतिजग्मो शोकान् गृहान् स एष लोके विख्यातः परीक्षिदिति यत्प्रभु गर्भे दृष्टमनुध्यायन् परीक्षेत नरेष्विह स्वराजपुत्र बवृधे आसु शुक्ल इवोडुपः आपूर्यमाण पितृभिः काष्ठाभिरिव सोन्वहं जक्ष्यमाणस्वमेधेन ज्ञातिद्रोहो जिहाशया
राजा लब्धधनोदध्या वन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरोच्युतचोदितः धनं प्रहीणमाजौहृ रुदीच्यं दिशि भूरिशः तेन संभृतसंभारो धर्मपुत्रो युधिष्ठिरः बाजीमेधैस्त्रीभिर्भितो यज्ञैः सम यजद्धरिम् आहुतो भगवान् रज्ञा जाजयित्वा द्विजनृपम् उवास कतिचिन्माशन् सुहृदं प्रियकम्यया ततो रज्ञाभ्यनुज्ञात कृष्णया सह बन्धुभिः जजौ द्वारपतिं ब्रह्मन् सार्जुनो जदुभिर्वृतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषयोपख्याने परीक्षिन् जन्माद्युत्कर्षो नाम द्वादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। ॐ यदक्षरं पदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। विमस्यापि रणे भङ्गो मुनिरोऽपि मतिभ्रमः यदि शुद्धम् अशुद्धं वा मम दोष न विद्यते मन्त्रतस्तन्त्रतश्छिद्रं देशकालारभस्तुतं सर्वं करोति निश्छिद्रं नाम संकीर्तनं तव यस्य स्मृत्या च नामुक्त्या तपयज्ञक्रियादिषु न्यूनं सम्पूर्णतं जानति सद्य वन्दे तमच्युतं। विष्णवे नमः विष्णवे नमः विष्णवे नमः। विष्णुस्मरणात् सकलं परिपूर्णमस्तु। हरि ओम। शान्तिः शान्तिः शान्तिः।